विजय कीर्ति लाभादि अर्थम कुलदेव्याः कृपा प्रसाद भक्ति रति प्रीति प्राप्ति अर्थम श्लोक परिसर मध्ये निवसितानां सर्वेषां जनानां आयुः आरोग्य ऐश्वर्य अभिवृद्धि अर्थम तृतीय अहनि जगदम्बिकायाः पूजनाख्यं जपाख्यं पाठाख्यं कर्म विजयनन्दः ब्राह्मण द्वारा महं करिष्ये। आचमनी मूकी देवानी माताजीનું ધ્યાન કરી આપવાનું। હરિ ઓમ ઓમ અંબે અંબિકેન્બારિકે નમાનયતિ કશ્ચન સસસ્યસ્વગઃ શુભદ્રિકાંતાં પીલવાસનિન્ન ઓમ જગદંબિકાयै નમો નમઃ। प्रार्थनापूर्वक पुष्पं समर्पयामि नमस्करोमि ध्यायामि चिंतयामि। एक आचमनी जल पकड़ी राखवानुं। ओम वनस्पतिर्भूतो गंगाढ्यो गंधवत्तमः आग्नेयः सर्वदेवानां धूपोऽयं गृह्यताम्। ओम जगदम्बिकायै नमो नमः। धूपम् आग्रापयामि भवति जल पकड़ी राखवानुं। आज्यं च वहनि संयुक्तं वहनिना योजितं मया दीपं गृहाणदेवेश त्रैलोक्यतिविलापः जगदम्बिकायै नमो नमः। तेजोमयं कर्मदीपं दर्शयामि भवति जल पकड़ी राखवानुं। ओम शर्करा खंडखाद्यानि दधिक्षीरभृतानि च आहारं भक्षभोज्यं च नैवेद्यं प्रतिगृह्यताम्। ओम गणेशादि पंचायत